ओम श्री परमात्मने नमः। ओम श्री परमात्मने नमः। अथ षष्ठोऽध्यायः। श्री भगवानुवाच। श्रीभगवानुवाच। अनाश्रितः कर्मफलम् कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव नय्यसंन्यस्तसंकल्पः योगी भवति कश्चन आरुरोक्षोर्मुनेर्योगम् कर्म कारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते यदा हिनेन्द्रियार्थेषु न कर्मस्वनुसज्जते सर्वसंकल्पसन्न्यासी योगारूढस्तदुच्यते उद्धरेदात्मनात्मानम् नात्मानमवसादयेत् आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतीर्थात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टास्मकाञ्चनः सुहृन्मित्रार्युदासीनः मध्यस्थद्वेष्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशेष्यते योगी युञ्जीत सततम् आत्मानं रहसि स्थितः
चित्तात्मा एकाग्रीयतचित्तात्मा निराशीर परिग्रहः निराशीरपरिग्रहः शुचो देशे प्रतिष्ठाप्य शुचो देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः स्थिरमासनमात्मनः नात्युच्छ्रितं नातिनीचं नात्युच्छ्रितं नातिनीचं चैलाजिनकुशोत्तरम् चैलाजिनकुशोत्तरम् तत्रैकाग्रं मनः कृत्वा तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्जात् उपविश्यासने युञ्जात् योगमात्मविशुद्धये योगमात्मविशुद्धये समं कायशिरोगीवम् समं कायशिरोग्रीवम् धारयन्नचलं स्थिरः धारयन्नचलं चिरः सम्प्रेक्ष्य नासिकाग्रं स्वम् सम्प्रेक्ष्य नासिकाग्रं स्वम् दिशश्चानवलोकयन् दिशश्चानवलोकयन् प्रशान्तात्मा विगतभिः प्रशान्तात्मा विगतभिः ब्रह्मचारि प्रतिष्ठितः ब्रह्मचारी प्रतिष्ठितः मनः संयम्य मच्चित्तः मनः संयममच्चित्तः युक्त आसीत मत्परः युक्त आसीत मत्परः युञ्जन्नेवं सदात्मानम् युञ्जन्नेवं सदात्मानं योगी नियतमानसः योगी नियतमानसः शान्तिं निर्वाणपरमाम् शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति मत्संस्थामधिगच्छति नात्यश्नतस्तु योगोऽस्ति नास्त्यस्तु योगोऽस्ति न चैकान्तमनस्नतः न चैकान्तमनस्करः न चादिस्वप्नशीलस्य स्वप्नशीलस्य जाग्रतो नैव चार्जुन जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य युक्तस्वप्नावबोधस्य योगो भवति दुःखः योगो भवति दुःखः यदा विनियतं चित्तम् यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यः निःस्पृहः सर्वकामेभ्यः युक्त इत्युच्यते तदा युक्त इत्युच्यते तदा यथा दीपो निवातस्थः यथा दीपो निवातस्थः नेङ्गते सोपमा स्मृता निर्गते सोपमाश्रिता योगिनो यतचित्तस्य योगिनो यतचित्तस्य युञ्जतो योगमात्मनः युञ्जतो योगमात्मनः यत्रो परमते चित्तम् यतो परमते चित्तम् निरुद्धं योगसेवया निरुद्धं योगसेवया यत्र चैवात्मनात्मानं यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति पश्यन्नात्मनि तुष्यति ॐ शान्तिः शान्तिः शान्तिः